भविष्यते यज्ञेषु वर्धते इदं सर्वं विश्वभूतान्यापः प्राणावापः पशवापो नमापो मृतमापः सम्राणापो विराणापः स्वराणापः छन्दागुष्यापो द्योतिगुष्यापो योगुष्यापः सत्यमापीपदपा देवता आपो भूर्भुवः सुवरापो यमुने कृष्णे गोदावरी सरस्वती नर्मदे सिन्धु कावेरी जलेऽस्मिन् सन्निधिं कुरु आयान्तु देव पूजार्थं यजमानस्य दुरितक्षरकारकाः कलशोदकेन पूजाद्रव्याणि सम्प्रोक्ष्य देवं आत्मानं च सम्प्रोक्ष्य पुष्पाक्षतान् गृहीत्वा ओम गणानां त्वा गणपतिगुं हवामहे कविं कवीनामुपमश्रवस्तमम् ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पदानः शृण्वन्नोतिभिः सीदसादनम् श्रीमहागणाधिपतिं साङ्गं सायुधं सवाहनं सजक्तिपत्नी पुत्रपरिवारसमेतम् अस्मिन् बिम्बे श्रीमहागणाधिपतिमावाहयामि स्थापयामि पूजयामि ओम असुनेते प्रणस्मास्यक्षः पुनः प्राणमिहाधेहि भोगम् सोमस्येमसूर्यमुच्चरन् दमनमते मृडयान स्वस्ति अमृतं वै प्राणामृतमाप प्राणानेव यथा स्थानमुपक्वयते वरदो भव सुमुखो भव सुप्रसन्नो भव स्थिरासनं कुरु ध्यानं वक्रतुण्ड महाकाय कोटिसूर्यसमप्रभा निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा गणाधिपतये नमः ध्यायामि श्रीमहागणाधिपतये नमः आवाहयामि श्रीमहागणाधिपतये नमः नवरत्नखचित हेमसिंहासनं समर्पयामि श्रीमहागणाधिपतये नमः पादयोः पाद्यं समर्पयामि श्रीमहागणाधिपतये नमः हस्तयोः अर्घ्यं समर्पयामि श्रीमहागणाधिपतये नमः आचमनीयं समर्पयामि औपचारिकस्नानम् ॐ भद्रं कर्णेभिः शृणुयाम देवाः भद्रं पश्येमाक्षभिर्यजत्राः स्तुष्टुवागुंसस्तनूभिः क्षेम देवहितं यदायुः स्वस्ति न इन्द्रो वृद्धश्रवः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु शान्तिः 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 ॐ लं नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं हर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि साक्षादात्मासि नित्यं हृदं वच्मि सत्यं वच्मि अवक्त्वं अवक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानोचानमवशिष्यम् अवपश्चात्तात् पुरस्तात् अवोत्तरात्तात् दक्षिणात्तात् अवोत्थात्तात् अवथरात्तात् सर्वतो मां पाहि पाहि समन्तात् वाङ्मयस्त्वं चिन्मयः आनन्दमयस्त्वं ब्रह्ममयः सच्चिदानन्दाद्वितीयोऽसि प्रत्यक्षं ब्रह्मासि ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं तत्तो जायते सर्वं जगदिदं तत्तस्तिष्ठति सर्वं जगदिदं त्वयिरयमेष्यति सर्वं जगदिदं त्वयि प्रत्येते भूमिरापो नलो निलो नभः चत्वारिवाक्प्रदाने गुणत्रयातीतः देहत्रयातीतः कालत्रयातीतः मूलाधारे स्थितोऽसि नित्यं शक्तित्रयात्मकः ध्यायन्ति नित्यं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वमिन्द्रस्त्वमग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मभूर्भुवस्सुवरो जलादिं पूर्वमुच्चार्य वर्णादीन् तदनन्तरम् अनुस्वारः परतरः अर्थेन्दुलसितं तारेण रुद्धं तत्त्वमनुस्वरूपं गगानपूर्वरूपं अकारो मध्यमरूपं अनुस्वारश्चाञ्जरूपं बिन्दुरुत्तररूपं नादसन्धानं संहिता सन्धिः गणेश विद्या गणगर्षिः गायत्री छन्दः श्रीमहागणपतिर्देवता गणपतये नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि प्रचोदयात्
एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणं वरदं हस्तैर्बिभ्राणं मूषकध्वजं रक्तौ लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुयुक्ताङ्गं रक्तपुष्पैः सुपूजितं भक्ताननुकम्बिनं देवं जगत्कारणमच्युतम् आविर्भूतं च दृष्ट्या